श्रीसुप्तम् ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्तजा चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं दिन्देयं रामश्वं पुरुषान् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीम् श्रियं देवी गोपौ भये श्रीमा देवी जुषताम् कासोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णां कामी गोपौ भये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टां ीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां कामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्बः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च सह प्रादुर्भुतो सुराष्ट्रेऽस्मिन् कीर्ति वृद्धिं ददातु मे शुत्वपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्मुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां कैष्णीम् ईश्वरीं सर्वभूतानां कामि गोपह्वयिष्यम् मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेयतामशः कर्दमे प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मेकुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चित्रितवस मे गृहे निज देवीं मातरं श्रियं वासय मेकुले आद्रां पुष्कर पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनी लक्ष्मीं जातवेदो वेदो म आवह आद्रा करिणीं यष्टिं सुवर्णां हेम माहिनीम् सूर्यमयीं लक्ष्मी जातवेदो वेदो म आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभुदं गावो दासोश्वान् विन्देयं पुरुषानहम् यशुचिः प्रयतो भूत्वा जिहुयादा पञ्च दशर्ज च श्रीकामः जपे पद्मानने पद्मगुरु पद्माक्षी पद्मसम्भवे तन्मे भरसि पद्माक्षी येन सख्यं प्रिये पद्मदलाय पाक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मम् मयि सन्निधस्त्वम् पुत्रपौत्रम् धनम् धान्यम्